Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। अथ वार्ताः। केन्द्रीय मन्त्रिमण्डलेन एकस्मिन् प्रस्तावे दिल्लीनगरस्य लालकिला इति रक्तदुर्गस्य समीपे आतंकवादी कार विस्फोट घटनायां नागरिकाणां प्राणहानिविषये गहनः शोकः प्रकाशितः। नष्टानां निर्दोषाणां प्राणानां सम्मानार्थं मन्त्रिमण्डलेन निमेषद्वयं मौनम् आचरितम्। मन्त्रिमण्डलेन राष्ट्रियसुरक्षायाः प्रत्येकस्य नागरिकस्य सुरक्षायाः च स्थायी प्रतिबद्धतायाः अनुरूपं सर्वेषां भारतीयानां जीवनस्य कल्याणस्य च रक्षणार्थं सर्वकारस्य दृढसङ्कल्पस्य पुनः पुष्टिः कृता। ह्यः मन्त्रिमण्डलस्य संगोष्ठ्याः अनन्तरं नवदिल्लीनगरे सञ्चारमाध्यमान् वार्ताहरान् च सूचयन् केन्द्रीयमन्त्री अश्विनी वैष्णवः अवदत् यत् मन्त्रिमण्डलम् अस्यां निरर्थकहिंसायां पीडितानां कृते श्रद्धाञ्जलिं प्रकाशयति, शोकग्रस्तपरिवारेभ्यः च हृदयेन शोकसंवेदनाः प्रकटयति। बोत्स्वाना अद्य चीता परियोजना इत्यस्य अन्तर्गतं भारतं प्रति स्थानान्तरणार्थं चित्रकाणां हस्तान्तरणं करिष्यति। राष्ट्रपतिः द्रौपदी मुर्मू अथ बोत्स्वानादेशस्य समकक्षस्य ड्यूमा बोको इत्यस्य च द्विपक्षीयवार्तायाः अन्ते ह्यः संयुक्तपत्रकारसमारोहस्य समये एतत् घोषितम्। इतः पूर्वं राष्ट्रपतिः द्रौपदी मुर्मुः गोबेरेन् नगरे बोत्स्वानादेशस्य राष्ट्रपतिना ड्यूमा बोको इत्यनेन सह द्विपक्षिकवार्तालापं कृत्वा परस्परहितस्य विस्तृतविषयेषु चर्चां कृतवती। व्यापारनिवेशे, कृषौ, पुनर्नवीकरणीय ऊर्जायां, स्वास्थ्ये, शिक्षायां, कौशलविकासे, रक्षणे, डिजिटल प्रौद्योगिक्याम् एतादृशेषु प्रमुखेषु क्षेत्रेषु सहयोगं वर्धयितुं विस्तृतचर्चासु उभयनेतृभ्यां सहमतिः प्रकटिता। आकाशवाण्याः संवाददात्रा उक्तं यत् भारतस्य बोत्स्वानादेशस्य च राष्ट्रपतिः गृहीतानां चीतानां गबोरेन् नगरस्य समीपे स्थिते एकान्तिकस्थानात् मुक्तेः साक्षिणौ भवतः। एतदायोजनं बोत्स्वानादेशेन भारताय चीतादानस्य प्रतीकात्मकं भविष्यति। एतत् हस्तान्तरणं द्वयोः देशयोः वन्यजीवरक्षणस्य द्विपक्षीयसहकार्यस्य नूतन अध्यायस्य आरम्भं सूचयति। भारते चित्रकसङ्ख्यायाः पुनरुत्थाने सहायतार्थं बोत्स्वाना भारताय 8 चित्रकाणां दानं करिष्यति। विदेशमन्त्री डॉ एस जयशंकरः ह्यः केनडादेशस्य G7 देशानां विदेशमन्त्रिणाम् उपवेशनम् अतिरिच्य केनडादेशस्य विदेशमन्त्रिणा अनिता आनन्देन सह मिलितवान्। एकस्मिन् अन्तर्जालीयसन्देशे डॉ जयशंकरः अस्य आयोजनस्य कृते अनिता आनन्दं प्रशंसितवान्। सममेव तेन उभयोः देशयोः मध्ये पारस्परिकसम्बन्धाः सुदृढाः भवेयुः इति आशा प्रकटिता। डॉ जयशंकरः मेक्सिको देशस्य विदेशमन्त्रिणा डॉ जुआन रामोन डेला वर्येण सह अपि मेलनं विहितवान्। सहैव उभयोः देशयोः मध्ये व्यापार, वाणिज्य, स्वास्थ्य, विज्ञान, प्रौद्योगिकी चेत्यादिषु क्षेत्रेषु सहयोगवर्धनाय परिचर्चा विहिता। ब्रिटेन देशस्य विदेशसचिवेन योवेट कूपर वर्यया सह सम्भाषयन् डॉ जयशंकरः द्विपक्षीयसम्बन्धेषु सकारात्मक प्रगतेः पुनः पुष्टिः कृता। कार्यक्रमस्य अवधौ सः ब्राजील देशस्य विदेशमन्त्रिणा मौरो वियरा, जर्मन देशस्य विदेशमन्त्रिणा सह दक्षिणाफ्रिका देशस्य विदेशमन्त्रिणा सह अपि मेलनं विहितवान्। बिहार विधानसभा निर्वाचनस्य मतगणना श्वः भविष्यति। बिहारस्य 38 मण्डलेषु 46 मतगणनाकेन्द्रेषु मतगणना भविष्यति। विद्युदीय मतदानयन्त्राणि येषु सर्वेषाम् अभ्यर्थीनां निर्वाचनभाग्यं मुद्रितम् अस्ति तानि सुभद्रकक्षेषु कठिनसुरक्षायां स्थापितानि सन्ति। पुरुष क्रिकेट क्रीडायां द्वन्द्वद्वयात्मक क्रिकेट टेस्ट क्रीडायां भारतं दक्षिणाफ्रिका देशस्य आतिथ्यं करोति।
उद्घाटनक्रीडा श्वः कोलकातानगरस्य ईडेन् गार्डन्स् इत्यत्र भविष्यति। अस्यां क्रीडायां शुभमन् गिल् नायकरूपेण दलस्य नेतृत्वं करिष्यति। इति वार्ताः। Please like, share and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you.